Spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Om. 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 Om Shri Ganeshaya Namaha. Om Shri Saraswatyai Namaha. Om Shri Gurubhyo Namaha. Samasta Kalyane Niratam Karunamayam Namami Chinmayam Devam Sadgurum Brahmavidwaram Sadgurum Brahmavidwaram यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यं प्राणान्नमो भगवते पुरुषाय तुभ्यम् ॐ नमो भगवते वासुदेवाय शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ईश्वरः परमः कृष्णः सच्चिदानन्दविग्रहः अनादिरादिर्गोविन्दः सर्वकारणकारणम् कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे प्रथासुतम् सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः रमापतिपदाम्भोज परिस्फुरति मानसम् सेनापतिमहं वन्दे विश्वक्सेनं निरन्तरम् प्रह्लाद नारद पराशर पुण्डरीक व्यासम्बरीश शुक शौनक भीष्मदाल्भ्यान् रुक्माङ्गदार्जुन वसिष्ठ विभीषणादीन् पुण्यानिमान् परमभागवतान् स्मरामि ॐ नमो भगवते वासुदेवाय जन्माद्यस्य यतोऽन्वयादितरतः चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयः यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोज्झितकैतवोऽत्र परमः निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः यं प्रव्रजन्तमनुपेतमपेतकृत्यम् द्वैपायनो विरह कातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिल श्रुतिसारमेकम् अध्यात्मदीपमतितितीर्षतान्तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनाम् नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये यस्य भगवताख्या सर्वेषां भक्तिदानृणां स एव करुणा सिन्धुः बोधितात्मा गुरुर्मम तस्मै श्रीवासुदेवाय धरणीसुररूपिणे गुरुवायुपुरेशाय तुभ्यं श्रीगुरवे नमः शङ्खचक्रगदा पद्मधारिणे गुरुरूपिणे गुरुवायुपुरेशाय
वासुदेवाय ते नमः। संसारसागरे मग्नं दीनं मां करुणानिधे कर्मग्राह गृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव। शुकरूप प्रबोधज्ञ सर्वशास्त्रविशारद एतत् कथा प्रकाशेन मदज्ञानं विनाशय। पीताम्बरं करविराजित चक्रशङ्खं कौमोदकी सरसिजं करुणासमुद्रम् राधा सहायमति सुन्दरमन्दहासं वातालये शमनिशं हृदि भावयामि। वातालये शमनिशं हृदि भावयामि। Pranams to the Lord. Pranams to all the Mahatmas in tonight's Srimad Bhagavat Mahapuran session. We are in Canto 3 and we are going to start with 19th chapter tonight with the intention to complete it. And hence we have taken the class a little early. Without wasting a time further, let us start. There are about 38 verses. We'll start first with 10 verses each. And then, or the balance 8 if somebody else is coming, otherwise we will finish chanting once. Okay, so let's get ahead. And Ajamma, first we'll start with you for the first 10 verses. Okay. अथ एकोनविंशोऽध्यायः। मैत्रेय उवाच मैत्रेय उवाच अवधार्य विरिञ्चस्य अवधार्य विरिञ्चस्य निर्व्यलीकामृतं वचः निर्व्यलीकामृतं वचः रहस्य प्रेम गर्भेण रहस्य प्रेम गर्भेण तदपाङ्गेन सोऽग्रहीत् तदपाङ्गेन सोऽग्रहीत् ततः सपत्नं मुखतः ततः सपत्नं मुखतः चरन्तमकुतो भयम् चरन्तमकुतो भयम् जघानोत्पत्य गदया जघानोत्पत्य गदया अनावसुरमक्षजः हनावसुरमक्षजः साहतातेन गदया साहता तेन गदया विहता भगवत्करात् विहता भगवत्करात् विघूर्णीता पतद्रेजे विघूर्णीता पतद्रेजे तदद्भुतमिव तदद्भुतमिवाभवत् तदद्भुतमिवाभवत् स तदा लब्धतीर्थोऽपि स तदा लब्धतीर्थोऽपि न बबाधे निरायुधम् न बबाधे निरायुधम् आनयन् समृद्धे धर्मम् मानयन् समृद्धे धर्मम् विश्वक्सेनं प्रकोपयन् विश्वक्सेनं प्रकोपयन् गदायामपविद्धायाम् गदायामपविद्धायाम् हाहाकारे विनिर्गते हाहाकारे विनिर्गते मानयामास तद्धर्मम् मानयामास तद्धर्मम् नाभं चास्मरद्विभुः सुनाभं चास्मरद्विभुः. Okay, these 5 first. Okay. मैत्रेय उवाच अवधार्य विरिञ्चस्य निर्व्यलीकामृतं वचः प्रहस्य प्रेम गर्भेण तदपाङ्गेन सोऽग्रहीत् ततः सपत्नं मुखतः श्चरन्तमकुतो भयम् जघानोत्पत्य गदया हनावसुरमक्षजः
साहता तेन गदया विहता भगवत्करात् विघूर्णिता पत्ररेजे तदद्भुतमिवाभवत् सतता लब्धतीर्थोऽपि न बबाधे निरायुधम् मानयन् समृद्धे धर्मम् विश्वक्सेनं प्रकोपयन् गदायामपविद्धायां हाहाकारे विनिर्गते मानाय मास तद्धर्मम् Manaya, no? सुनाभं Manaya. मानयामास तद्धर्मम् सुनाभं चास्मरद्विभुः तं व्यग्रचक्रन्दिति पुत्राधमेन तं व्यग्रचक्रन्दिति पुत्राधमेन स्वपार्षदमुख्येन विषज्जमानम् स्वपार्षदमुखेन विसर्जमानम् चित्रावाचो तद्विदाङ्खे चराणाम् चित्रावाचो तद्विदं खेचराणाम् तत्रास्मासन् स्वस्ति ते मुञ्जहीति तत्रास्मासन् स्वस्ति ते मुञ्जहीति सतं निशाम्य सतं निशाम्यात्तरथाङ्गमग्रतः सतं निशाम्यात्तरधं सतं निशाम्यात्तरथाङ्गमग्रतः व्यवस्थितं पद्मपलाशलोचनम् व्यवस्थितं पद्मपलाशलोचनम् विलोक्य चामर्षपरिप्लुतेन्द्रियः विलोक्य चामर्ष परिप्लुतेन्द्रियः रुषा स्वदन्तच्छदमादशश्वसन् रुषास्वदन्तच्छदमादस्वच्छन् Okay, sorry swadantach. So that cha will come in the ta. Swadantach. That cha when then chadamadasha chadamadashachvasan. Swadantach स्वदन्त chadamadashachvasan. Sha will also have a dvitva sound. Shachvasan tachadama. Like that. रुषा स्वदन्तच्छदमादश्वसन् Correct. Yes. Do these two verses. One tongue twister. तं व्यग्रचक्रं दितिपुत्राधमेन स्वपार्षदमुख्येन विसज्जमानम् चित्रावाचो तद्विदं खेचराणाम् तत्रास्मासन् स्वस्तिते मुञ्जयीति सतं निशाम्यात्तरथाङ्गमग्रतः व्यवस्थितं पद्मपलाशलोचनम् विलोक्य चामर्ष परिप्लुतेन्द्रियः रुषा स्वदन्तच्छदमादश्वसन् Very good. करालदंष्ट्रश्चक्षुर्भ्याम् कराळदंष्ट्रश्चक्षुभ्याम् चक्षुर्भ्याम् करालदंष्ट्रश्चक्षुर्भ्याम् कराळदंष्ट्रश्चक्षुर्भ्याम् सञ्चक्षाणो दहन्निव सञ्चक्षाणो दहन्निव अभिप्लुत्य स्वगदया अभिप्लुत्य स्वगदया हतोऽसीत्याहनद्धरिम् हतोऽसीत्याहनद्धरिम् Shall I repeat? No, we'll do two more. पदासव्येन तां साधो पदासव्येन तां साधो भगवान् यज्ञसूकरः
भगवान् यज्ञसूकरः लीलयामि शतः शत्रोः लीलयामिषतः शत्रोः प्राहरद्वातरंहसम् प्राहरद्वातरंहसम् आह चायुधमाधत्स्व आह चायुधमादत्स्व घटस्वत्वं जिगीषसि घटस्वत्वं जिगीषसि इत्युक्तः स तदा भूयः इत्युक्तः स तथा भूयः ताडयन्त्यनदत्भृशम् ताडयन् व्यसनदृशम् व्यसन, व्यन. Sorry? You said vyasanat, it is vyanadad. Oh, sorry. Vyasana meaning is different. Vyanadat bhrusam. Yeah. Yeah. Okay, these three now. करालदंष्टश्चक्षुर्भ्यां सञ्चक्षाणो दहन्निव अभिप्लुत्य स्वगदया अतोऽसीत्याहनर्धरिम् पदासव्येन तां साधो भगवान् यज्ञसूकरः लीलयामिषतः शत्रोः प्राहरद्वातरं हसम् अहचायुधमादत्स्व घटस्वत्वं जिगीषसि इत्युक्तः स तथा भूयः ताडयन् व्यनदत्भृशम्. Very good. Only it was not aha chayudha and ghataswatvam. Swatvam will get Aha. a vitvas. We said Aha. aha. Ki matra and ghata swatvam. That swa will have a vitvasam. Ghataswatvam. घटस्वत्वं जिगीषसि. Correct. Yes. Madam, just a minute. But call me Varsha. Please don't call me. Just call me Varsha. वर्षा जी, आपको गुरु पूर्णिमा की हार्दिक शुभकामनाएं. Thank you. Thank you. And bless you also. Before I forget, because I keep forgetting the things at my this age, no? So that's why before I forget, I want to say that. May I be always eligible to receive your blessings. And may Jagat Guru You Krishna shower are his my blessings. guru. You are in Brahma, and I am just your Shishya. So let me first do that pranam to you, and with your all kindness and what should I say? I don't know anything, but no words to express. But I'm so thankful to you. Like, I should actually thank you for allowing me to serve you and receive your blessings. May the Narayana sitting in you be pleased Not with me, whatever you. little seva which I am able to do, and He's allowed me to do. I'm so May I be under happy. your blessings. Yes, thank you. Thank you. This is no little seva, Varshaji. You're changing us. So, what can we say? Rajamma has rightly expressed. Actually, I am changing in the process. How Those I used to take sessions, now how it has transformed me actually. So you all have see, allowed you are me. maybe you are younger to me, but when you are in Guru Sthanam, so I am in Shishya Sthanam. So I have to do pranams. That's it. So we have to always respect whoever is our Guru. That is what we are learning from the books and the scriptures, right? Am I correct or not? You tell me, Varshaji. It's just that you are correct in what you are saying, but actually I'm not teaching. Y'all are already, I'm lucky to have already learned people. And we are just having one time together, and y'all are allowing me to do it. Otherwise, it would have been somebody else who would have done, and we would have been listening. So it is it's See, his this is will. all what I think is the connection is been given by the God to me. With you. Everything is being done by Him only. That is what I think. Or whatever happens in this world, whatever is happening every day to day, everything, something is there. Everything is done by Him only. He is the initiator and He does everything. So I believe truly all these things.
So the connection also with you, suddenly it has come. I never expected that it would come like this. It happened. Everything is for our good only. That is what. Thank you, I'm Raja. so thankful. Sorry to interrupt like this. In the beginning only I thought of saying, but I keep forgetting, as I told you, no, because my age is like that. So I'm not so sharp. That's why. Sorry. Yeah, No, let us continue. good to receive your blessings. Thank you. Okay, we continue. Lalitamma, we'll start with you. तांस आपततीं वीक्ष्य तां स आपततीं वीक्ष्य भगवान् समवस्थितः भगवान् समवस्थितः जग्राहलीलया प्राप्ता जग्राहलीलया प्राप्ताम् गरुत्मानिव पन्नगीम् गरुत्मानिव पन्नगीम् स्वपौरुषे प्रतिहते स्वपौरुषे प्रतिहते हतमानो महासुरः हतमानो महासुरः नैच्छद्गदान् दीयमानाम् नैच्छद्गदां दीयमानाम् हरिणा विगतप्रभः हरिणा विगतप्रभः जग्राह त्रिशिखं शूलम् जग्राह त्रिशिखं शूलम् पद्वित्वा जग्राह त्रिशिखं शूलम् जग्राह त्रिशिखं शूलम् ज्वलज्वलनलोलुपम् ज्वलज्वलनलोलुपम् यज्ञाय धृतरूपाय यज्ञाय धृतरूपाय विप्रायाभिचरन् यथा विप्रायाभिचरन् यथा Do these three. तां स आपततीं वीक्ष्य भगवान् समवस्थितः जग्राहलीलया प्राप्ताम् गरुत्मानिव पन्नगीम् स्वपौरुषे प्रतिहते हतमानो महासुरः नैच्छद्गदां दीयमाना हरिणा विगतप्रभः जग्राह त्रिशिखं शूलम् ज्वलज्वलनलोलुपम् यज्ञाय धृतरूपाय यज्ञाय धृतरूपाय विप्रायाभिचरन् यथा तदोजसा दैत्यमहाभटार्पितम् तदोजसा दैत्यमहाभटार्पितम् चकासदन्तः ख उदीर्णदीधिति चकासदन्तः खदुदीर्णदिधिति दीधिति उदीर्णदिधिति दीर्घ चकासदन्तः खदुदीर्णदिधिति दीधिति. The D is a dirgha, alpa prana, then dhiti. चक्रेण चिच्छेद निशात नेमिना चक्रेण चिच्छेद निशात नेमिना हरिर्यथा तार्क्ष्यपतत्रमुज्झितम् हरिर्यथा तार्क्ष्यपतत्रमुज्झितम् वृक्णे स्वशूले बहुधारिणा हरेः वृक्णे स्वशूले बहुधारिणा हरेः प्रत्येत्य विस्तीर्णमुरो विभूतिमत् प्रत्येत्य विस्तीर्णमुरो विभूतिमत् प्रवृद्ध रोषः स कठोरमुष्टिना नदन् प्रहृत्यान्तरधीयतासुरः
न तन् प्रकृत्यान्तरधीयतासुरः These two. तदोजसा दैत्यमहाभटार्पितं चकासदन्तः कौदीर्णदीधिति चक्रेण चिच्छेदनिशातनेमिना हरिर्यथा दार्क्ष्यपतत्रमुज्झितं वृक्णे स्वशूले बहुधारिणा हरेः प्रत्येत विस्तीर्णमुरो विभूतिमत् प्रवृद्धरोषः स कठोरमुष्टिना न तन् प्रकृत्यान्तरधीयतासुरः तेनेत्थमाहतः क्षत्तर्भः तेनेत्थमाहतः क्षत्तः तेनेथमाहतः क्षत्तः भगवानादिसूकरः भगवानादिसूकरः नाकम्पतमना क्वापि नाकम्पतमना क्वापि स्रजाहत इव द्विपः स्रजाहत इव द्विपः अथोरुधा सृजन्माया अथोरुधा सृजन्मायाम् योगमायेश्वरे हरौ योगमायेश्वरे हरौ यां विलोक्य प्रजास्त्रस्ताः यां विलोक्य प्रजास्त्रस्ताः प्रजास्त्रस्ताः यां विलोक्य प्रजास्त्रस्ताः मेनिरेस्योपसंयमम् मेनिरेस्योपसंयमम् We are on 19th chapter, 18th verse, third canto. प्रववृर्वायवश्चण्डाः प्रववुर्वायवश्चण्डाः I think I said something else. प्रववुर्वायवश्चण्डाः प्रववुर्वायवश्चण्डाः तमः पांसवमैरयन् तमः पांसवमैरयन् दिग्भ्यो निपेतुर्ग्रावाणः दिग्भ्यो निपेतुर्ग्रावाणः क्षेपणैः प्रहिता इव क्षेपणैः प्रहिता इव द्यौर्नष्टभगणाभ्रौघैः द्यौर्नष्टभगणाभ्रौगैः भ्रौघैः द्यौर्नष्टभगणाभ्रौघैः सविद्युत्स्तनयित्नुभिः सविद्युत्स्तनयित्नुभिः वर्षद्भिः पूयके शास्त्रक् वर्षद्भिः पूयके शास्त्रक् विन्मूत्रास्थीनि चासकृत् विन्मूत्रास्थीनि चासकृत् गिरयः प्रत्यदृश्यन्तः गिरयः प्रत्यदृश्यन्तः नानायुधमुचो नघ नानायुधमुचो नघ दिग्वाससो यातु धान्यः दिग्वाससो यातु धान्यः शूलिन्यो मुक्तमूर्धजाः शूलिन्यो मुक्तमूर्धजाः 3.19.21 going on. बहुभिर्यक्षरक्षोभिः बहुभिर्यक्षरक्षोभिः पत्यश्वरथकुञ्जरैः पत्यश्वरथकुञ्जरैः आततायिभिरुत्सृष्टाः आततायिभिरुत्सृष्टाः हिंस्रावाचोति वैशसाः
हिंस्रावाचोति वैशसाः तेनेथ माहतः क्षत्तः भगवानादिसूकरः नाकम्पतमना क्वापि स्रजाहत इव द्विपः अथोरुधा सृजन्माया योगमायेश्वरे हरौ यां विलोक्य प्रजास्त्रस्ताः मेनिरेस्योपसंयमम् प्रभवुर्वायवश्चण्डाः तमः पांसवमैरयन् तेभ्यो निपेतुर्ग्रावाणः क्षेपणैः प्रहिता इव द्यौर्नष्टभगनाभ्रौघैः सविद्युत्स्तनयित्नुभिः वर्षद्भिः पूयके शास्त्रविन्मूत्रास्थीनि चासकृत् गिरयः प्रत्यदृश्यन्तः नानायुधमूर्चो नघ दिग्वाससो यातु धान्यः शूलिन्यो मूर्धजः दिग्वाससो यातु धान्यः शूलिन्यो मुक्तमूर्धजाः बहुभिर्यक्षरक्षोभिः पत्यश्वरथ कुञ्जरैः आततायिभिरुत्सृष्टाः हिंस्रावाचोति वैशसाः. Thank you, Lalitama. Maitreya continued. Hearing the words of Brahma, which were free from guile and sweet as nectar, the Lord heartily laughed and accepted his prayer with a glance laden with love. Thereupon the divine boar sprang and aimed his mace at the chin of his enemy in the form of that demon who was stalking fearlessly before him. Struck by the demon with his own mace, however, it slipped from the Lord's hand and looked splendid as it fell down whirling. This was something miraculous, as it were. Even though he had an opportunity, the demon refused to strike his unarmed foe and respected the law of a single combat, thereby kindling the fury of the universal Lord. As his mace fell and a cry of alarm rose, the Almighty Lord acknowledged the demon's love of righteousness and invoked his discus Sudarshan. As the discus began to revolve and the Lord was contending at close quarters with the chief of his attendants, who had now been born as Hiranyaksha, there issued from every direction strange expressions uttered by those who were witnessing the scene from the aerial cars and had no knowledge of Lord's real reality, saying, "May victory attend you. Pray dispatch him." When he beheld the Lord, who had eyes as big and lovely as the petals of lotus, standing in the position before him, and further saw him armed with a discus, his senses were overpowered with indignation, and hissing, he bit his lips in great resentment. The demon, who had fearful tusks, stared at Sri Hari as though he would burn him, and springing into the air, aimed his mace at him, exclaiming at the same time, "You are slain." The Lord, who had assumed the form of a boar that presented all the sacrifices, playfully knocked it down with his left foot. O saintly Vidura, even as it came upon him with the force of a tempest while the enemy was still looking on. The Lord then said, "Take up your weapon and try again, eager as you are to conquer me." Challenged in these words, the demon aimed his mace, stood firm, and caught it, even as it came, with the same ease as Garuda would seize a serpent. The great demon felt humiliated and was put out of countenance when his valor was thus frustrated,
and he was reluctant to take back the mace which was being offered by Sri Hari. He now took a trident which was propitious as flaming fire for hurling it against the Lord, who was Yajna personified, even as one would use spells for a malevolent purpose against a holy Brahmana. Hurled with all his strength by the mighty Daitya, the glowing trident shone all the brighter in the sky. Sri Hari, however, tore it to pieces with his discus, which had sharp-edged rim, even as Indra cut down the wing of Garuda dropped by the latter. In that, so once upon a time, see the footnote, once upon a time, Garuda snatched away nectar from the gods in the heaven in order to liberate his mother Vinata from the thraldom of his stepmother Kadru. Thereupon, Indra hurled his thunderbolt against Garuda with a view to respecting the infallibility of Indra's weapon. Garuda, who otherwise invincible, being Lord's own mount, dropped one of his wings, which was shattered to pieces by the thunderbolt. That's the one story. So that's there in the footnote, which that's why that example came, how he had, which had that sharp edge, even as Indra cut down the wing of Garuda dropped by the light. It's Garuda allowed to keep the respect of the Vajra. It is in that sense, that footnote. Indra's Vajra. The demon got enraged when his trident was cut to pieces by the discus of Sri Hari. He therefore advanced towards the Lord and roaring aloud smote him with his hard fist on his broad chest, which bore the mark of Sri Vatsa, and then went out of sight. Hit in this manner by the demon, O Vidura, the Lord who appeared as the first boar did not feel the least quaking in any part of his body, any more than an elephant would when struck with a wreath of flowers, or broth of flowers. He now employed many conjuring tricks against Srihari, the Lord of Yoga Maya, at the sight of which people were filled with alarm and thought the dissolution of the universe was near. Fierce winds began to blow, which spread darkness occasioned by dust, and stones came in volleys from every quarter as if thrown from slings. The luminaries in the heaven disappeared due to the sky being overcast with masses of clouds, which were accompanied by lightning and thunder and frequently rain, pus, hair, blood, feces, urine, and bones. Mountains discharging weapons of various kinds appeared. O sinless Vidura, as also naked demonesses armed with tridents, their hair hanging loose. Most cruel and savage slogans were uttered by hosts of yakshas and rakshasas, who were all of a ruffian type and either marched on foot or rode on horses or elephants or in chariots. मैत्रेय उवाच अवधार्य विरिञ्चस्य निर्गलितामृतं वचः रहस्य प्रेम गर्भेण तदपाङ्गेन सोग्रहीत् ततः स पत्नं मुखतः चरन्तमकुतो भयं जघानोत्पत्य गदया हनावसुरमक्षजः साहता तेन गदया विहता भगवत्करात् विघूर्णिता पतद्रेजे तदद्भुतमिवाभवत् स तदा लब्धतीर्थोऽपि न बबाधे निरायुधं मानयन् समृद्धे धर्मं विश्वक्सेनं प्रकोपयन् गदायामपविद्धायां हाहाकारे विनिर्गते मानयामास तद्धर्मं सुराभं चास्मरद्विभुः तं व्यग्रचक्रन्दिति पुत्राधमेन स्वपार्षदमुख्येन विषज्जमानं चित्रावाचो तद्विदाङ्खेचराणां तत्रास्मासन् स्वस्तिते मुञ्जहीति सतन्निशाम्यात्तरथाङ्गमग्रतः व्यवस्थितं पद्मपलाशलोचनं विलोक्य चामर्ष परिप्लुतेन्द्रियः वृषास्वदन्तच्छतमातशच्छ्वसन् करालदंश्रश्चक्षुर्भ्यां सञ्चक्षाणो दहन्निव अभिप्लुत्य स्वगदया हतोऽसीत्याहनद्धरिं पदासव्येन तां साधो भगवान् यज्ञसूकरः लीलयामि शतः शत्रोः प्राहरद्वातरंहसम् आह चायुधमाधत्स्व घटस्व त्वं जिगीषसि इत्युक्तः स तदा भूयः
ताडयन् व्यनदद्भृशम् तां स आपततीं वीक्ष्य भगवान् समवस्थितः जग्राह लीलया त्राक्तां गरुत्मानिव पन्नगीं स्वपौरुषे प्रतिहते हतमानो महासुरः नैच्छद्गदां दीयमानां हरिणा विगतप्रभः जग्राह त्रिशिखं शूलं ज्वलज्वलनलोलुपं यज्ञाय धृतरूपाय विप्रायाभिचरन्यथा तदोजसा दैत्यमहाभटार्पितं चकासदन्त छ उदीर्णदीधिति चक्रेण चिच्छेद निशातमेनिना हरिर्यथा तार्क्षपतत्र मुज्झितम् वृकणे स्वशूले बहुधारिणा हरेः प्रत्येत्य विस्तीर्णमुरो विभूतिमत् प्रवृद्ध रोषः स कठोरमुष्टिना नदन् प्रहृत्यान्तरधीयतासुरः तेनेत्थमाहतः क्षत्तः भगवानादिसूकरः नाकम्पतमना क्वापि स्रजाहत इव द्विपः अथोरुधा सृजन्माया योगमायेश्वरे हरौ यां विलोक्य प्रजास्त्रस्ताः मेनिरेस्योपसंयमम् प्रववुर्वायवश्चण्डाः तमः पांसवमैरयन् दिग्भ्यो निपेतुर्ग्रावाणः क्षेपणैः प्रहिता इव द्यौर्नष्टभगणाभ्यौघैः विद्युत्स्तनयित्नुभिः वर्षद्भिः पूयके शास्त्रक् विण्मूत्रास्थीनि चासकृत् गिरयः प्रत्यदृश्यन्तः नानायुधमुचो नघ दिग्वाससो यातु धान्यः शूलिन्यो मुक्तमूर्धजाः बहुभिर्यक्षरक्षोभिः पत्यश्वरथकुञ्जरैः आततायिभिरुत्सृष्टाः हिंस्रावाचोति वैशसाः. Quite terrifying verses it was, and difficult to chant also, because that power has to be seen. Nikhilama. प्रादुष्कृतानां मायानाम् आसुरीणां विनाशयत् सुदर्शनास्त्रं भगवान् प्रायुं तदयितन्त्रिपात् तदादिते समभवत् सहसा हृदि वेपथुः स्मरन्त्या भर्तुरादेशम् सनाच्चाश्रुप्रसुश्रुवे विनष्टासु स्वमायासु भूयश्चाव्रज केशवम् correct? Oh, भूयश्चाव्रज केशवम्, sorry. भूयश्चाव्रज्य केशवम् वृषोपगूहमानो वृषोपगूहमानो मुम् ददृशेव स्थितं बहिः तं मुष्टिभिर्विनिघ्नन्तम् वज्रसारैरधोक्षजः करेण कर्णमूले हन् यथा त्वाष्ट्रं मरुत्पतिः प्रादुष्कृतानां मायानाम् आसुरीणां विनाशयत् सुदर्शनास्त्रं भगवान् प्रायुं तदयितन्त्रिपात् तदादिते समभवत् सहसा हृदि वेपथुः स्मरन्त्य भर्तुरादेशम् स्तनाच्चाश्रुप्रसुश्रुवे विनष्टासु स्वमायासु
भूयश्च वज्रकेशवम् से व्रज्य व्रज्य भूयश्च व्रज्य केशवम् वृषोपगूहमानो मुं ददृशेव स्थितं बहिः तं मुष्टिभिर्विनिघ्नन्तं वज्रसौर वज्रस वज्रसार वज्रसारैरधोक्षजः करेण कर्णमूले हन् यथा त्वाश्रं मरुत्पतिः स आहतो विश्वजिताह्यवज्ञया स आहतो विश्वजिताह्यवज्ञया परिभ्रमद्गात्रौदस्तलोचनः परिभ्रमद्गात्रौदस्तलोचनः विशीर्णबाह्वङ्घ्रिशिरोरुहोपत विशीर्णबाह्वङ्घ्रिशिरोरुहोपतत् यथा नगेन्द्रो लुलितो नभस्वता यथा नगेन्द्रो लुलितो नभस्वता क्षितौ शयानन्तमकुण्ठवर्चसम् क्षितौ शयानन्तमकुण्ठवर्चसम् करालदंष्ट्रम् परिदष्टदच्छदम् करालदंष्ट्रं परिदष्टदच्छदम् अजादयो वीक्ष शशंसुरागता अजादयो वीक्ष्य शशंसुरागता अहो इमां को नु लभेत संस्थितिम् अहो इमां को नु लभेत संस्थितिम् यं योगिनो योगसमाधिनारहो यं योगिनो योगसमाधिनारहो रहो रहः यं योगिनो योगसमाधिनारहः यं योगिनो योगसमाधिनारहः ध्यायन्ति लिङ्गादसतो मुमुक्षया ध्यायन्ति लिङ्गादसतो मुमुक्षया तस्यैष दैत्यऋषभः पदाहतः तस्यैष दैत्यऋषभः पदाहतः मुखं प्रपश्यंस्तनुमुत्सृसर् मुखं मुखं प्रपश्यंस्तनुमुत्ससर्जः मुखं प्रपर्श्यौस्तनुमुत्ससर्जः एतौ तौ पार्षदावस्य ये तौ तौ पार्षदावस्य शापाद्यातावसद्गतिम् पुनः कतिपयैस्थानम् पुनः कतिपयैस्थानम् प्रपत्स्येतेह जन्मभिः प्रपत्स्येतेह जन्मभिः देवाऊचुः देवाऊचुः नमो नमस्तेऽखिल यज्ञतन्तवे नमो नमस्तेऽखिलयज्ञतन्तवे स्थितौ गृहीतामलसत्त्वमूर्तये स्थितौ गृहीतामलसत्त्वमूर्तये दिष्ट्या हतोऽयं जगतामरुन्तुदः दिष्ट्या हतोऽयं जगातमरुन्तुदः जगता दिष्ट्या हतोऽयं जगतामरुन्तुदः त्वत्पादभक्त्या वयमीश निर्वृताः त्वत्पादभक्त्या वयमीश निवृताः निर्वृताः त्वत्पादभक्त्या वयमीश निर्वृताः स आहतो विश्वजिता ह्यवज्ञा परिभ्रमद्गात्रौदस्तलोचनः विशीर्णबाह्वङ्घ्रिशिरोरुहोपतत् यथा नगेन्द्रो लुलितो नभस्वता क्षितौ शयानन्तमकुण्ठवर्चसं करालदंष्ट्रं परिदष्टदच्छदम्
अजादयो वीक्ष्य शशंसुरागता अहो इमां को नु लभेत संस्थितिम् यं योगिनो योगसमाधिनारहः ध्यायन्ति लिङ्गादसतो मुमुक्षया तस्यैष दैत्यऋषभः पदाहतः मुखं प्रपश्यंस्तनुमुत्ससर्जः सर्जः ये तौ तौ पार्षदाव ये तौ तौ पार्षदावस्य शापाद्यातावसद्गतिं पुनः कतिपयै स्थानं प्रपत्स्येते ह जन्मभिः देवाऊचुः नमो नमस्ते किल यज्ञतन्तवे स्थितौ गृहीतामलसत्त्वमूर्तये दिश्चाहतो यं जगतामरुन्तुदः त्वत्पादभक्त्या वयमीश निर्वृताः. Thank you, Mithilaji. I'll borrow your one shloka and I'll give it to Sri Hari. The Lord who presented all the sacrifices in his person now discharged his beloved discus Sudarshana, which was capable of dispersing the Mayas displayed by the demon. That very moment, all of a sudden, a shudder ran through the heart of Diti, Hiranyaksha's mother, as she recalled the words of her lord, the sage Kashyapa, and blood flowed from her breast. When he saw his magic forces dispelled, he went into the presence of Lord Keshava once more and, full of rage, encompassed him within his arm in order to crush him. But to his great amazement and chagrin, he found the Lord standing outside the circle of his arms. As he now began to strike the Lord with his fists, which were harder than adamant, Lord Adhokshaja, who is beyond sense perception, slapped him in the root of his ear. Even as Indra, the lord of the Maruts or gods of winds, hit the demon Vrita, son of Twashta, the architect of gods. Though struck indifferently by the Lord, the conqueror of all, the demon's body began to reel. The eyeballs bulged out of their sockets, and he fell down dead like a gigantic tree uprooted by the wind. His arms, legs, and hair on the head broken and scattered. Brahma and others who had now arrived on the spot saw the demon with fearful tusks lying on the ground, biting his lips, the glow on his face yet unfaded, and admiringly said, "Oh, who could meet such a blessed death?" Struck by a forefoot of the Lord, whom yogis meditate upon in seclusion through yoga in the form of abstract meditation, seeking freedom from their limitation, which is unreal, and gazing on his countenance, his crushed jewel of Aditi's son has shuffled off his mortal coil. These two demons, Hiranyakashipu and Hiranyaksha, are no other than Lord's own attendants who have attained to this accursed state, have been born as demons through a curse pronounced by sage Sanaka and his three brothers. After going through some more births, they will return to their divine abode. The god addressed the Lord, "Hail, hail to you, the source of all sacrifices, who have assumed a form of consisting of pure sattva for the purpose of maintaining this world. Fortunately for us, this demon, who was torment to the worlds, has been slain by you, and we too, O Lord, are at ease now through the devotion to your feet." प्रादुष्कृतानां मायानाम् आसुरीणां विनाशयत् सुदर्शनास्त्रं भगवान् प्रायुं तदैतं त्रिपात् तदादिते समभवत् सहसा हृदि वेपथुः स्वरं त्याभर्तुरादेशं स्तनाचाश्रुप्रसुश्रुवे विनष्टासु स्वमायासु भूयश्चाव्रज्य केशवं वृषोपगूहमानो मुं ददृशेव स्थितं बहिः तं मुष्टिभिर्विनिघ्नन्तं वज्रसारैरधोक्षजः करेण कर्णमूले हन् यथा त्वाष्ट्रं मरुत्पतिः स आहतो विश्वजिताह्यवज्ञया हरिभ्रमद्गात्रौदस्तलोचनः विशीर्णबाह्वङ्घ्रिशिरोरुहोपतत् यथा नगेन्द्रो लुलितो नभस्वता
क्षितौ शयानन्तमकुण्ठवर्चसं करालदंष्ट्रं परिदष्टदच्छदं ध्वजादयो वीक्ष्य शशंसुरागता अहो इमां को नु लभेत संस्थितिं यं योगिनो योगसमाधिनारहः ध्यायन्ति लिङ्गादसतो मुमुक्षया तस्यैष दैत्यहृषभः पदाहतः मुखं प्रपश्यंस्तनुमुत्ससर्जः एतौ तौ पार्षदावस्य शापाद्यातावसद्गतिं पुनः कतिपयैस्थानं प्रपत्स्येते ह जन्मभिः देवाऊचुः नमो नमस्तेऽखिलयज्ञतन्तवे स्थितौ गृहीतामलसत्त्वमूर्तये दिष्ट्या हतोऽयं जगतामरुन्धुदः त्वत्पादभक्त्या वयमीश निर्वृताः। श्रीहरिजी मैत्रेय उवाच मैत्रेय उवाच एवं हिरण्याक्षमसह्य विक्रमम् एवं हिरण्याक्षमसह्य विक्रमम् ससादयित्वा हरिरादिसूकरः ससादयित्वा हरिरादिसूकरः जगामलोकं स्वमखण्डितोत्सवम् जगामलोकं स्वमखण्डितोत्सवम् समीडितः पुष्करविष्टरादिभिः समीडितः पुष्करविष्टरादिभिः मया यथानूक्तमवादिते हरेः मया यथानोक्तमवादिते हरेः कृतावतारस्य सुमित्रचेष्टितम् कृतावतारस्य सुमित्रचेष्टितम् यथा हिरण्याक्ष उदारविक्रमः यथा हिरण्याक्ष उदारविक्रमः महामृधे क्रीडनवन्निराकृतः महामृधे क्रीडनवन्निराकृतः मैत्रेय उवाच एवं हिरण्याक्षमसह्य विक्रमम् ससादयित्वा हरिरादिसूकरः जगामलोकं स्वमखण्डितोत्सवम् समीडितः पुष्करविष्टरादिभिः मया यथानोक्तमवादिते हरेः कृतावतारस्य सुमित्रचेष्टितम् यथा हिरण्याक्ष उदारविक्रमः महामृधे क्रीडनवन्निराकृतः। Maitreya continued, having thus killed Hiranyaksha for irresistible prowess, Sri Hari, who had appeared in the form of the first bow, retired to his own divine realm, which is the abode of uninterrupted joy, while Brahma, who has a seat on a lotus, and others extolled him. I have narrated to you, as I was told by my preceptor, O good friend, the exploits of Sri Hari, who came down to the material plane in the form of the divine boar, and how that Hiranyaksha of mighty valor was knocked down by him like a plaything in that great encounter. Maitreya uvacha evam hiranyakshamasahya vikramam sasadayitva hariradi jagama lokam swamakhanditotsavam samiditah pushkara vishtaradibhihi maya yathanuktamavadite harehe कृतावतारस्य सुमित्रचेष्टितं यथा हिरण्याक्ष उदारविक्रमः महामृधे क्रीडनवं निराकृतः। सूत उवाच इति कौशारवाख्याताम्। If you want to change the pitch, please change, Sri Hariji. आश्रित्य भगवत्कथाम् क्षत्तानन्दं परं लेभे महाभागवतो द्विज अन्येषां पुण्यश्लोकानाम् उद्दाम यशसां सताम्
उपश्रुत्य भवेन्मोदः उपश्रुत्य भवेन्मोदः श्रीवत्साङ्कस्य किं पुनः श्रीवत्साङ्कस्य किं पुनः योगजेन्द्रं झषग्रस्तम् योगजेन्द्रं झषग्रस्तम् ध्यायन्तं चरणाम्बुजम् ध्यायन्तं चरणाम्बुजम् क्रोशन्तीनां करेणूनाम् कोशन्तीनां क्रो करेणूनां क्रो क्रो क्रोशन्तीनां करेणूनां कृच्छ्रतो मोचयद्धृतम् कृच्छ्रतो मोचयद्धृतम् तं सुखाराध्यं ऋजुभिः तं सुखाराध्यं रुजिभिः सुखाराध्यं ऋजुभिः तं सुखाराध्यमृजिभिः अनन्यशरणैर्नृभिः अनन्यशरणैर्नृभिः कृतज्ञः को न सेवेत कृतज्ञः को न सेवेत दुराराध्यमसाधुभिः दुराराध्यमसाधुभिः अहः दुराराध्यमसाधुभिः दुराराध्यमसाधुभिः हिः दुराराध्यमसाधुभिः लीस्पो यू कैन डू सूत उवाच इति कौशारवाख्याताम् आश्रित्य भगवत्कथाम् शतानन्दं परल्लेभे महाभागवतो द्विज अन्येषां पुण्यश्लोकानाम् उद्दामयशसां सताम् उपश्रुत्य भवेन्मोदः श्रीवत्साङ्कस्य किं पुनः योगजेन्द्रं झषग्रस्तं ध्यायन्तं चरणाम्बुजम् क्रोशन्तीनां करेणूनां कृच्छ्रत्रो मे च यद्धृतम् कृच्छ्रतो मोचयत् कृच्छ्रतो मोचयद्धृतम् तं सुखाराध्यमृजुभिः अनन्यशरणैर्नृभिः कृतज्ञः को न सेवेत दुराराध्यमसाधुभिः यो वै हिरण्याक्षवधं महाद्भुतम् यो वै हिरण्याक्षवधं महाद्भुतम् विक्रीडितं कारणसूकरात्मनः विक्रीडितं कारणसूकरात्मनः शृणोति गायन्त्यनुमोदतेञ्जसा शृणोति गायत्यनुमोदतेञ्जसा विमुच्यते ब्रह्मवधा विमुच्यते ब्रह्मवधादपि द्विजाः विमुच्यते ब्रह्मवधादपि द्विजाः एतन्महापुण्यमलं पवित्रम् एतन्महापुण्यमलं पवित्रम् धन्यै यशस्यं पदमायुराशिषाम् धन्यै यशस्यं पदमायुराशिषाम् प्राणेन्द्रियाणायुधिशौर्यवर्धनम् प्राणेन्द्रियाणायुधिशौर्यवर्धनम् नारायणोऽन्ते गतिरङ्गशृण्वता नारायणोऽन्ते गतिरङ्गशृण्वताम् ॐ तत्सत् इति श्रीमद्भागवते महापुराणे ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पारमहंस्यां संहितायां तृतीयस्कन्धे हिरण्याक्षवधो नामैकोनविंशोऽध्यायः हरि ओम् तत्सत्
तृतीयस्कन्धे हिरण्याक्षवधो नामैकोनविंशोऽध्यायः। हरि ओम् तत्सत्। Yes, please read. यो वै हिरण्याक्षवधं महाद्भुतं विक्रीडितं कारणसूकरात्मनः शृणोति गायत्यनुमोदतेऽञ्जसा विमुच्यते ब्रह्मवधादपि द्विजाः। एतन्महापुण्यमलं पवित्रं धन्यै यशस्यं पदमायुराशिषम् धन्यै यशस्यं पदमायुराशिषां प्राणेन्द्रियाणायुधिशौर्यवर्धनम् नारायणोऽन्ते गतिरङ्गशृण्वताम्। ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे हिरण्याक्षवधो नामैकोनविंशोऽध्यायः। हरि ओम् तत्सत्। Suta continued. Hearing the narrative of the Lord as it was told by the sage Maitreya, Vidura, who was great devotee of the Lord, derived supreme delight. O holy sage, one rejoices to hear the life account even of virtuous souls of sacred renown and extensive fame. There will be no limit then to one's joy on hearing the story of the Lord who bears the mark of Srivatsa. The Lord quickly delivered from a difficult situation the lordly elephant who, when seized by an alligator, fixed his mind on his lotus feet in the midst of his female companions, who all shrieked in distress. What grateful soul is there who would not devote oneself to such a master, who can be easily pleased by guileless men, resorting exclusively to him for protection, though the unrighteous find it difficult to propitiate him? He, O holy Brahmanas, is speedily and completely absolved even from the sin attaching to the murder of a Brahmana who listens to, sings, or even applauds the story of the most wonderful pastime, that is, the destruction of Hiranyaksha at the hands of the Lord who assumed the form of a boar for the sake of rescuing the earth. This most sacred narrative confers extraordinary merit, wealth, fame, longevity, and all the objects of one's desire. On the field of battle, it promotes the strength of one's vital organs and organs of action. Those who listen to it at the last moment of their life find their asylum in Lord Narayana, O dear Shaunaka. Thus ends the 19th discourse entitled The Death of Hiranyaksha in Book 3 of the great and glorious Bhagavata Purana, otherwise known as Paramahamsa Samhita. Suta uvacha iti kaushāravakhyatāṃ āśritya bhagavat kathāṃ kshattānandam parallethe mahabhagavato dvija अन्येषां पुण्यश्लोकानां उद्धाम यशसां सतां उपश्रुत्य भवेन्मोदः श्रीवत्सां कस्य किं पुनः योगजेन्द्रं झषग्रस्तं ध्यायन्तं चरणाम्बुजं क्रोशन्तीनां करेणूनां कृच्छ्रतो मोचयद्धृतं तं सुखाराध्यमृजुभिः अनन्यशरणैर्नृभिः कृतद्यः को न सेवेत पुराराध्यमसाधुभिः यो वै हिरण्याक्षवधं महाद्भुतं विक्रीडितं कारणसूकरात्मनः शृणोति गायत्यनुमोदतेऽञ्जसा विमुच्यते ब्रह्मवधादपि द्विजाः एतन्महापुण्यमलं पवित्रं धन्यं यशस्यं पदमायुराशिषां प्राणेन्द्रियाणायुधिशौर्यवर्धनम् नारायणोऽन्ते गतिरङ्गशृण्वताम्। ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे हिरण्याक्षवधो नामैकोनविंशोऽध्यायः। सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द। With his immense krupa, we have completed this chapter so easily with so much time and balance. We are not wasting the time. Getting into the next chapter. Radha Krishnan ji will start with you. Atha Vimshodhyayah.
अथ विंशोऽध्यायः शौनक उवाच शौनक उवाच महीं प्रतिष्ठामध्यस्य महीं प्रतिष्ठामद्यस्य सौते स्वायम्भुवो मनुः सौदे स्वायम्भुवो मनुः कान्यन्वतिष्ठद्वाराणि कान्यन्वदिष्टद्वाराणि मार्गायावरजन्मनाम् मार्गायावरजन्मनाम् क्षत्ता महाभागवतः क्षत्ता महाभागवतः कृष्णस्यैकान्तिकः सुहृत् कृष्णः सैगान्दिकः सुहृत् कृष्णस्यैकान्तिक कृष्णस्यैकान्तिकः सुहृत् यस्तत्याजाग्रजम् कृष्णे यस्तत्याजाग्रजं कृष्णे यस्तत्याजाग्रजम् कृष्णे सारी यस्तत्याजाग्रजं कृष्णे तापत्यमघवानिति सापत्यमखवानिति द्वैपायनादनवरः द्वैपायनादनवरः महित्वेतस्य देहजः महित्वेतस्य देहजः सर्वात्मनाश्रितः कृष्णम् सर्वात्मनाश्रितः कृष्णम् तत्परांश्चाप्यनुव्रतः तत्परांश्चाप्यनुव्रतः किमन्वपृच्छन्मैत्रेयम् किमन्वपृच्छन्मैत्रेयम् विरजास्तीर्थसेवया विरजास्तीर्थसेवया उपगम्य कुशावर्तः उपगम्य कुशावर्तः आसीनं तत्त्ववित्तमम् आसीनं तत्त्ववित्तमम् तयोः संवदतो सूत तयोः संवदतो भूत सूत सूत sorry वदतो तयोः सूत तयोः संवदतो सूत प्रवृत्ता ह्यमलाः कथाः प्रवृत्ता ह्यमलाः कथाः आपो गाङ्गा इवाघग्निः आबो गाङ्गा इवाग्निः हरेः पादाम्बुजाश्रयाः हरेः पादाम्बुजाश्रयाः तानः कीर्तय भद्रन्ते तानः कीर्तय भद्रन्ते कीर्तन्योदारकर्मणः कीर्तन्योदारकर्मणः रसज्ञः को नु तृप्येत रसज्ञः को नु तृप्येत हरिलीलामृतं पिबन् हरिलीलामृतं पिबन् एवमुग्रश्रवाः पृष्टः एवमुग्रश्रवाः पृष्टः उग्रश्रवाः पृष्टः एवमुग्रश्रवाः पृष्टः ऋषिभिर्नैमिषायनैः ऋषिभिर्नैमिषायनैः भगवत्यर्पिताध्यात्मः भगवत्यर्पिताध्यात्मः तानाह श्रूयतामिति तानाह श्रूयतामिति चैव अथ विंशोऽध्यायः शौनक उवाच महीं प्रतिष्ठामद्यस्य सौदे स्वायम्भुवो महीं मनु प्रतिष्ठामध्यस्य महीं प्रतिष्ठामद्यस्य सौदे स्वायम्भुवो मनुः कान्यन् कान्यन्वदिष्ठद्वाराणि मार्गायावरजन्मनां
क्षत्ता महाभागवतः कृष्णः सैगान्तिकः सुहृत् यस्तत्याजाग्रजं कृष्णे सावत्यमखवानिति द्वैपायनादनवरः महित्वे तस्य देहजः सर्वात्मनाश्रितः कृष्णं तत्परांश्चाप्यनुव्रजः किमन्वपृच्छन्मैत्रेयं विरजास्तीर्थसेवया उपगम्य कुशावर्तः आसीनं तत्त्ववित्तमम् तयो संवददोऽसूत प्रवृत्ता ह्यमलाः कथाः आबो गाङ्गा इवाग्निः हरेः पादाम्बुजाश्रयाः तानः कीर्तय भद्रं ते कीर्तन्योदारकर्मणः रसज्ञः को नु तृप्येत हरिलीलामृतं पिबन् एवमुग्रश्रवः पृष्टः नैमिषायनैः पिता sorry किमात्र भगवत्यर्पिताध्यात्मः भगवत्यर्पिताध्यात्मः तानाह श्रूयतामिति श्रुदीर्घ भगवत्यर्पिताध्यात्मः तानाह श्रूयतामिति. Shaunaka said, having secured a foothold in the shape of the earth, O son of Suta, Romaharshana, what means did Swayambhuva Manu adopt for evolving the other creatures that were yet to see the light? Vidura was great devotee of the Lord and a devoted friend of Sri Krishna. He abandoned his own elder brother Dhritarashtra along with the latter's son Duryodhana and others because they had offended against Sri Krishna by turning a deaf ear to his counsel and behaving inimically towards his beloved Pandavas. Sprung from the loins of the sage Dvaipayana, Vedavyasa, he was in no way inferior to him in glory. Nay, he was devoted to Sri Krishna with all his being and attached to his devotees. Further cleansed of all his sins by resorting to sacred places, what else did he inquire of the sage Maitreya, the foremost among the knowers of the truth, or meeting him at Kushavarta, Haridwar, where he was living? In the course of their conversation, O Sutta, there must have proceeded sacred stories centering round the lotus feet of Sri Hari, and hence capable of wiping out all sins like the waters of Holy Ganga that have their source in those very feet. May God bless you. Please narrate to us those very stories of the Lord whose noble deeds are the only achievements worth glorifying. What man who has his aesthetic sense developed would feel sated with drinking in the nectar-like stories of Sri Hari's pastimes? Questioned thus by the sages staying in the Naimisha, Ugrashrava, with his mind fixed on the Lord, said to them, listen. Shaunaka uvacha mahim pratishthamadhyasya saute swayambhuvo manuho kanyanvatishtadvarani margayavara janmanam chatta mahabhagavataha krishnasyaikam surat yastatyajagrajam krishne sapatyamaghavaniti द्वैपायनादनवरः महित्वे तस्य देहजः सर्वात्मनाश्रितः कृष्णं तत्परांश्चाप्यनुव्रतः किमन्वपृच्छन् मैत्रेयं विरजास्तीर्थसेवया उपगम्य कुशावर्तः आसीनं तत्त्ववित्तमम् तयो संवदतो सूत प्रवृत्ता ह्यमलः कथाः आपो गाङ्गा इवाग्निः हरेः पादाम्बुजाश्रयाः तानः कीर्तय भद्रन्ते
कीर्तन्योदारकर्मणः रसज्ञः को न तृप्येत हरिलीलामृतं पिबम् एवमुग्रश्रवाः पृष्टः ऋषिभिर्नैमिषायनैः भगवत्यर्पिताध्यात्मः तानाह श्रूयतामिति. Continue. सूत उवाच सूत उवाच हरेर्धृतक्रोडतनोस्वमायया हरेर्धृतक्रोडतनो स्वमायया निशम्य गोरुद्धरणं व्रसातलात् निशम्य गोरुद्धरणं रसातलात् लीलां हिरण्याक्षमवज्ञयाहतम् लीलां हिरण्याक्षमवज्ञया हतम् सञ्जातहर्षो मुनिमाह भारतः सञ्जातहर्षो मुनिमाह भारतः. सूत उवाच हरेर्धृतक्रोटतनो स्वमायया निशम्य गोरुद्धरणं रसातलात् लीलां हिरण्याक्षमवज्ञया हतम् सञ्जातहर्षो मुनिमाह भारतः. The continued, Vidura was delighted to hear the story of the Lord, who, having assumed by his own divine will the semblance of a boar, had enacted the sport of lifting up the earth from the bottom of the ocean and indifferently killed the demon Hiranyaksha. He then spoke to the sages as follows. Suta uvacha hare dhritakrodatanoस्वमायया निशम्य गोरुद्धरणं व्रसातलात् लीलां हिरण्याक्षमवज्ञया हतम् सञ्जातहर्षो मुनिमाह भारतः. विदुर उवाच विदुर उवाच प्रजापतिपतिः सृष्ट्वा प्रजापतिपतिः सृष्ट्वा प्रजासर्गे प्रजापती प्रजासर्गे प्रजापतीन् किमारभत मे ब्रह्मन् किमारभत मे ब्रह्मन् प्रब्रूह्यव्यक्तमार्गवित् प्रब्रूह्य व्यक्तमार्गवित् ये मरीच्यादयो विप्राः ये मरीच्यादयो विप्राः यस्तु स्वायम्भुवो मनुः यस्तु स्वायम्भुवो मनुः ते वै ब्रह्मण आदेशात् ते वै ब्रह्मण आदेशात् कथमेतदभावयन् सद्वितीयः किमसृजन् सद्वितीयः किमसृजन् स्वतन्त्रा उत कर्मसु स्वतन्त्रा उत कर्मसु आहोस्वित्संहताः सर्वः आहो स्वित्संहता सर्वः इदं स्म समकल्पयन् इदं स्म समकल्पयन्. विदुर उवाच प्रजापतिपतिः सृष्ट्वा प्रजासर्गे प्रजापतीन् किमारभत मे ब्रह्मन् प्रब्रूह्यव्यक्तमार्गवित् ये मरीच्यादयो विप्राः यस्तु स्वायम्भुवो मनुः ते वै ब्रह्मण आदेशात् कथमेतभावयन् एतद कथमेतद ते वै ब्रह्मण आदेशात् कथमेतदभावयन् सद्वितीया किमसृजन् स्वतन्त्रा उत कर्मसु आहोस्वित्संहता सर्वः इदं मम समकल्पयन्. मम नो इदं स्म आहोस्वित्संहता सर्वः idam sma samakalpayan. Yes. Oh, thank you, Radhakrishnan. Vidura said,
knowing as you do things unperceived by us, tell me, O holy sage, what Brahma, the lord of Prajapatis, did for the purpose of creating living beings after evolving the Prajapatis. How did the sage Marichi and other Brahmanas, as well as Swayambhuva Manu, evolve the creation in obedience to Brahma's command? Did they evolve it in conjunction with their wives or remaining independent in their action? Or did they all jointly produce it? विदुर उवाच प्रजापतिपति सृष्ट्वा प्रजासर्गे प्रजापतीन् किमारभत मे ब्रह्मन् प्रब्रूह्य व्यक्तमार्गवित् ये मरीच्यादयो विप्राः यस्तु स्वायम्भुवो मनुः देवै ब्रह्मण आदेशात् कथमेतदभावयन् सद्वितीयः किमसृजन् स्वतन्त्रा उत कर्मसु आहोत्स्वित् संहताः सर्वः इदं स्म समकल्पयन्. Sorry. Let's continue. Shobhaji. Maitreya uvacha. Maitreya uvacha. Daivena durvitarkyena. Daivena durvitarkyena. Parena nimishena cha. Parena nimishena cha. Jatakshobhat bhagavatah. जातक्षोभा भगवतः महानासीत् गुणत्रयात्. महानासीत् गुणत्रयात्. रजः प्रधानान् महतः. रजः प्रधानान् महतः. त्रिलिङ्गो दैव चोदितात्. त्रिलिङ्गो दैव चोदितात्. जातः ससर्ज भूतादिः. जातः ससर्ज भूतादिः. यदादीनि पञ्चशः. वियदादीनि पञ्चशः. तानि चैकैकशः स्रष्टुम्. तानि चैकैकशः स्रष्टुम्. असमर्थानि भौतिकम्. असमर्थानि भौतिकम्. संहत्य दैव योगेन. संहत्य दैव योगेन. हैममण्डमवासृजन्. हैममण्डमवासृजन्. शोषयिष्टाब्धिसलिले. शोषयिष्टाब्धिसलिले. आण्डकोशो निरात्मकः. आण्डकोशो निरात्मकः. साग्रं वै वर्षसाहस्रम्. साग्रं वै वर्षसाहस्रम्. अन्ववात्सीत्तमीश्वरः. अन्ववात्सीत्तमीश्वरः. तस्य नाभेरभूत्पद्मम्. तस्य नाभेरभूत्पद्मम्. सहस्रार्कोरुदीथिति. सहस्रार्कोरुदीथिति. सर्वजीवनिकायौकः. सर्वजीवनिकायौकः. यत्र स्वयमभूत्स्वरात्. यत्र स्वयमभूत्स्वराट्. मैत्रेय उवाच दैवेन दुर्वितर्क्येण परेणानिमिषेण च जातक्षोभात् भगवतः महानासीत् गुणत्रयात्. रजः प्रधानान् महतः. त्रिलिङ्गो दैव चोदितात्. जातः ससर्ज भूतादिः.
वियदादीनि पञ्चशः तानि चैकैकशः स्रष्टुम् असमर्थानि भौतिकम् संहत्य दैवयोगेन हैममण्डमवासृजन् शोषयिष्टाब्धिसलिले आण्डकोशो निरात्मकः साग्रं वै वर्षसाहस्रम् अन्ववात्सीत्तमीश्वरः तस्य नाभेरभूत्पद्मं सहस्रार्कोरुदीधिति सर्वजीवनिकायौकः यत्र स्वयमभूत् स्वराट्. Very sweet to hear your chanting. So it's should get whole Bhagavad chanted from this. Very nice it will be. Maitreya replied, when the equilibrium of the three gunas got disturbed through the agency of prarabdha, the working of which is difficult to comprehend, the Supreme Spirit presiding over Prakriti and Kala, as well as through mere proximity to the Lord, the Mahat Tattva was evolved therefrom. From the Mahat Tattva, in which the element of Rajas predominates, as impelled by the destiny of the Jivas, was evolved the ego, which is of three kinds. And the ego, in its turn, evolved many a group of 5 principles, such as 5 gross elements. The other, see the footnote. The other group of 5 principles beside the 5 gross elements are the 5 subtle elements, the 5 sense perceptions, the 5 organs of action, and 2 groups of 5 deities severally presiding over the 5 senses and the 5 organs. Severally unable to produce the material universe, they combined with the help of the divine energy and were able to evolve a shining egg. For over 1,000 years, the egg lay on the waters of the causal ocean in lifeless state. After that, the Lord entered it. From the navel of the Lord, as presiding over the egg, sprang a lotus that possessed the dazzling splendor of 1,000 suns and was intended to be the abode of all living beings. Brahma himself emanated from this very lotus. Maitreya uvacha दैवेन दुर्वितर्केण परेणा निमिषेण च जातक्षोभात् भगवतः महानासीत् गुणत्रयात् रजः प्रधानान् महतः त्रिलिङ्गो दैव चोदिता जातस्य सर्जभूतादिः व्यदादीनि पञ्चशः तानि चैकैकशः स्रष्टुम् असमर्थानि भौतिकम् संहत्य दैवयोगेन हैममण्डमवासृजन् शोषयिष्टाब्धिसलिले आण्डकोशो निरात्मकः साग्रं वै वर्षसाहस्रम् अन्ववात्सीतमीश्वरः तस्य नाभेरभूत्पद्मं सहस्रार्कोरुदीधिति सर्वजीवनिकायौकः यत्र स्वयमभूत् स्वराट्. Continue. सोऽनुविष्टो भगवता यस्येते सलिलाशये लोकसंस्थां यथा पूर्वम् निर्ममे संस्थया स्वया ससर्जच्छायया विद्याम् छायया only ससर्जच्छायया विद्याम् पञ्चपर्वाणमग्रतः तामिश्रमन्धतामिश्रम् तमो मोहो महातमः विससर्जात्मनः कायम्
नाभिनन्दं स्तमोमयम् नाभिनन्दस्तमोमयम् नन्दस् नन्दंस् अनुस्वारम् विससर्जात्मनः कायं नाभिनन्दस् नादिनन्दंस्तमोमयम् करेक्ट जगृहुर्यक्षरक्षांसि जगृहुर्यक्षरक्षांसि रात्रिं क्षुत्रुट्समुद्भवाम् रात्रिं क्षुत्रुट् समुद्भवाम् क्षुत्रुभ्यामुपसृष्टास्ते क्षुत्रुभ्यामुपसृष्टास्ते तञ्जग्धुमभिदुद्रुवुः तञ्जग्धुमभिदुद्रुवुः मा रक्षतैनं जक्षध्वम् मा रक्षतैनञ्जक्षध्वम् इत्यूचुः क्षुत्रुडर्दिताः इत्यूचुः क्षुत्रुडर्दिताः देवस्थानाः संविघ्नः You want to go to open the door? No, my husband will go. Sorry. Thank you. देवस्थानाः संविघ्नः मामाञ्जक्षत रक्षत मामाञ्जक्षत रक्षत अहो मे यक्ष रक्षांसि अहो मे यक्ष रक्षांसि प्रजायूयं बभूविथ प्रजायूयं बभूविथ सोऽनुविष्टो भगवता यस्येते सलिलाशये लोकसंस्थां यथा पूर्वं निर्ममे संस्थया स्वया ससर्जच्छायया विद्यां पञ्चपर्वाणमग्रतः तामिस्रमन्थतामिस्रं तमो मोहो महातमः विससर्जात्मनः कायं नाभिनन्दंस्तमोमयम् जगृहुर्यक्षरक्षांसि रात्रिं क्षुत्रुट् समुद्भवाम् क्षुत्रुभ्यामुपसृष्टास्ते तञ्जग्धुमभिदुद्रुवुः क्षुत्रुभ्यामुपसृष्टास्ते तञ्जग्धुमभिदुद्रुवुः मा रक्षतैनं जक्षध्वम् इत्यूचुः क्षुत्रुडर्दिताः देवस्थानाः संविघ्नः मां जक्षत रक्षत अहो मे यक्ष रक्षांसि प्रजायूयं बभूविथ. Thank you, Shobhaji. Venkateshji, can you do the same verses again from 17 onwards? Sonu Vishnu. सोऽनुविष्टो भगवता यस्येते सलिलाशये लोकसंस्थां यथा पूर्वं निर्ममे संस्थया स्वया ससर्जच्छायया विद्यां पञ्चपर्णानमग्रतः तामिस्रं ततो मोहो तमो महात्मः विससर्जात्मनः कायं नाभिनन्दस्तमोमयम् जगृहुर्यक्षरक्षांसि रात्रिं क्षुत्रुट्
समुद्भवां क्षुत्तभ्या Shutrudhyam. क्षुत्रुभ्यामुपसृष्टास्ते तं जग्मुः मां रक्षतैनं जक्षध्वम् इत्युचु क्षुत्रुदर्शिताः देवस्नानाहं संविघ्नो Samvignaha. मां च रक्षत अहो मे यक्ष रक्षांसि प्रजायूयं बभूविथ. Very nice. Thank you, Keshi. When the Lord who sleeps on the waters, forming the support of the cosmos, entered his heart as the inner controller, Brahma, the creator, started creating hierarchy of various worlds according to the plan evolved by him in the preceding kalpas. At the very outset, he evolved out of his shadow, ignorance, the 5 varieties of avidya, nascence, that is Tamisra, Andhatamisra, Tamas, Moha, and Mahamoha. For the meaning of these terms, see verse 2 of Discourse 12 above. We'll have to go ahead to see that later. Brahma, that would be a homework. Brahma threw off that body of his in the form of shadow, for he did not like it, made up as it was darkness, ignorance. The Yakshas and Rakshasas who had sprung therefrom took possession of that body, which continued in the form of night and is the source of hunger and thirst. Overpowered by the hunger and thirst, they ran to devour him from all sides. Spare him not out of compassion, thinking that he is our father. Eat him up. They all cried, oppressed as they were with hunger and thirst. The god Brahma grew nervous at this unexpected turn and pleaded with them, pray eat me not, but spare me, for you have all been born as sons to me, O Yakshas and Rakshasas. सोऽनुविष्टो भगवता यस्येते सलिलाशये लोकसंस्थां यथा पूर्वं निर्ममे संस्थया स्वया सससर्जच्छायया विद्या पञ्चपर्वाणमग्रतः तामिस्रमन्धतामिस्रं तमो मोहो महातमः विससर्जात्मनः कायं नाभिनन्दं स्तमोमयं जगृहुर्यक्षरक्षांसि रात्रिं क्षुत्रुट्समुद्भवा क्षुत्रुद्धामुपसृष्टास्ते तञ्जग्धुमभिदुद्रुवुः मा रक्षतैनं जक्षध्वम् यद्यूचुः क्षुत्रुडार्तिदाः देवस्थानाः संविघ्नः मामाञ्जक्षत रक्षत अहो मे यक्ष रक्षांसि प्रजायूयं बभूविथ. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ॐ शान्ति शान्ति शान्तिः. हरिः ओम्. श्रीगुरुभ्यो नमः. हरिः ओम्. श्रीकृष्णार्पणमस्तु. With his immense kripa, we entered into 20th chapter, which was not scheduled, but this is how he does, so that next week we can complete the chapter. If everybody is comfortable, we'll meet again at 6 o'clock. And can we keep 6 o'clock as a standard time? Henceforth, if it is comfortable, especially US, UK, if it is not an odd time, what can we have so that we can do more of verses? Sure. No problem. Thank you, Rajamma. And I rushed towards the end because 2 minutes late into daily Gita, they will be waiting. Because it's going to get sweeter now. The Srishtit Patti starts. Somehow we should reach as early as possible to Lord's Janma and then so many other things. Canto 5 will take time because it's so much prose which you are probably listening now in the recordings that are going. So many mistakes even I do. So eventually as we learn in the session, we will grow and overcome our mistakes. So next week again at 6 o'clock, we'll complete that 20th chapter. We'll enter 21st as well. So we'll
keep it going as fast as possible. Thank you you. everyone for joining. Hari Om. Thank you. Hari Thank you, Om. Varshaji. Thank you. Hari Om, Varshaji. So much. Yeah. Keep camera on, come for chanting, don't hide. Okay, Varshaji. Hari Om.